श्रोत्राद्वाश्च प्राणिश्चमुखादग्निरजायत। બધા ભગવાન ઉપર જવા દેજો। વિઘ્નમયજંત દેવાસ્તાની ધર્માણિ પ્રથમાન્યાસન્ન તે હનાકં મહિમાનઃ સચંદ્ય यत्र પૂર્વે સાધ્યાઃ સન્તિ દેવાઃ। ओम अद्भ्यः दम्रतः पृथिवेरसाश्च विश्वकर्मणः समवर्तताग्रे तशतष्टाविदतद्रूपमेति तन्मर्चस्देवत्वमाजानमग्रे वेदामेतं पुरुषन्महन्तमादित्यवर्णन्तमजः परस्तात् त्वमेव विदित्वार्ति मृत्युर्मेति नान्यपन्थान्य विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् अतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मण रुचं ब्राह्मण जनयन्तो देवा अग्रे तद्ब्रुवन् जस्त्वेवं ब्राह्मणो विद्यात स देवा असन्व श्रीश्च ते लक्ष्मीश्च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं इष्णन्निघाना मुम्मैघान सर्वलोकं म एघान।